வேற ஏதாவது பாருங்க, பாரதிய சம்ஸ்கிருதி சொல்லுங்க. டு ஸ்பீக் இன் சான்ஸ்கிரிட். तथा राजा तथा प्रजा. इदे धर्मो रक्षति रक्षितः धर्मो रक्षति रक्षितः इति वाक्यं महाभारते विद्यते. यः धर्मं रक्षति तं धर्मो रक्षत्येव. रामायणे अपि कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः इति अस्ति. तत् सनातनधर्मेपि एवमेव न्यायः अस्ति. किन्तु आधुनिककाले जनाः समष्टिजीवनं न कुर्वन्ति, परन्तु व्यष्टिजीवनमेव. पूर्वं किमासीत्? तत्र मम संसारः, मम पत्नी, मम पतिः, अपि च मम पुत्राः पुत्र्यः, मम पिता, मम मातापितरौ, मम बन्धुः इत्यादि आसीत्. मम इति स्थाने अस्माकं संसारस्य सदस्याः इति आसीत्. मम अस्माकम् इति पदद्वयं विद्यते. अत्रैव भेदः दृश्यते. मम इति व्यष्टिः, अस्माकमिति समष्टिः. सर्वदा तत्र मम सुखं कुत्र अस्ति, मम लाभः कुत्र अस्ति, मम किं प्राप्यते इत्येव अस्माकं चिन्तनं भवति इदानीं. परन्तु पूर्वं तथा नासीत्. मम इत्यंशस्य त्यागं कृत्वा तत्र अस्माकं शुभः कुत्र अस्ति, अस्माकं हितः कुत्र अस्ति इत्येव तत्र चिन्तनम् आसीत्. इत्यत्र यथा उक्तम्, अस्माकं संसारः, संसारस्य सदस्याः, तत्पश्चात् अस्माकं समाजः, तत्पश्चात् अस्माकं देशः, अस्माकं राज्यम्, अस्माकं देशः इति तत्र व्यापकता दृश्यते. व्याप्तिः अपि तत्र वर्धते. परन्तु यदा व्यक्तिज्ञानम् आगच्छति तदा तत्र आङ्ग्लभाषायां बहु न्यारो डौन् इति वदति किल, तथा भवति. यत्किञ्चित् क्रियते अस्माकं कृते तत्सर्वं तत्र वृथैव भवति. यतः मम सुखम् इत्यत्र अस्माकं सुखं मिलितमेव अस्ति. यदि अस्माकं कुटुम्बस्य सदस्याः तुष्टाः नास्ति, सन्तुष्टाः न सन्ति, तदा किं भवति? वयमपि असन्तुष्टाः एव. यदि अस्माकं सम्बन्धिनः सर्वे तत्र समृद्धाः सुखिनः न भवन्ति, तदा अस्माकं सुखं कुतः? मम इति तत्र अस्माकं कुटुम्बस्य अहमपि सदस्यः एव. तत्र सुकुटुम्बस्य हितं मम हितं, समाजस्य हितं मम हितं, राज्यस्य हितं मम हितं, देशस्य हितं मम हितम् इति तत्र मिश्रणं भवति. तत्र मिश्रणम् इत्यत्र तत्र भेदः एव नास्ति. ततः तत्र मम सुखम् इति कुत्र अस्ति? मातापितरौ वृद्धाप्ये, विशेषतः तत् रिटैर्मेण्ट् अनन्तरं किं चिन्तयन्ति? ओ, मम पुत्रः मम सुखं प्रति न गणयति, मम हितं प्रति न चिन्तयति, मम आरोग्यं प्रति तत्र किमपि ज्ञानं नास्ति इत्यादिकं सर्वदा अस्माभिः तत्र समस्याः
तत्र दृश्यन्ते। परन्तु यदि भवान् एवं चिन्तयति, किं भोः, इदानीं मम पुत्रः तत्र युवकः तत्र कार्यालयं गच्छति, तस्य बहु विशेषकार्याणि सन्ति, अतः मम विषये चिन्तनं कर्तुं समयः नास्ति इत्यादिकं यदि चिन्तनम् आगच्छति, तत्पश्चात् तत्र स्वसा अस्ति, तदा किं चिन्तनं भवति? स्वसापि तस्याः शिशवः सन्ति, तस्याः बान्धवाः आगच्छन्ति, तत्र गृहकृत्यनिमित्तं तस्याः मनसि तत्र विचाराः उत्पद्यन्ते, अतः मम कृते चिन्तनं कर्तुं न शक्यते इति यदि अस्माकं मनसि समाधानम् आगच्छति, तदा व्यष्टिविषये तत्र क्रोधः कुत्र, अतृप्तिः कुत्र, अशान्तिः कुत्र? इदानीम् अस्मिन् विषये अस्माकं शास्त्राणि कथं मार्गदर्शनं कुर्वन्ति इति पश्यामः। उदाहरणार्थं व्यासविरचितमहाभारते केचन प्रसङ्गाः विद्यन्ते। प्रथमं तावत् युधिष्ठिरः कृष्णेन प्रेरितः द्रोणस्य विषये असत्यं वदति किल, अश्वत्थामो हतः इति। पश्चात् कुञ्जरः इति उक्तवान्, अस्तु, परन्तु तत्र ज्ञानमासीत्। इदानीम् अहम् असत्यं वदामि इति ज्ञानम् आसीत् किल। पुनः अत्र एवं चिन्तनीयम्, कौरवाः पाण्डवाः सन्ति, पाण्डवाः कौरवाः सन्ति, पाण्डवाः तत्र सत्यवन्तः, कौरवाः तत्र असत्यवन्तः, अधर्मज्ञाः इत्यादिकम् अस्माभिः उच्यते किल। परन्तु पश्यतु सत्यं किमस्ति इति। पाण्डवाः यद्यपि धर्मवादिनः, सत्यवादिनः, तथापि कौरवाणां विषये बहुषु प्रसङ्गेषु तत्र मिथ्यावादिनः दृश्यन्ते किल। यथा मया उक्तं, पाण्डवानां ज्येष्ठः युधिष्ठिरः तथापि असत्यम् उक्तवान् कृष्णेन प्रेरितः। देन् कृष्ण असत्यम् उक्तवान्। जयद्रथः अस्ति, जयद्रथस्य मरणं सायं पूर्वमेव भवेदिति निश्चयः आसीत्। तत्कृते किं कृतवान् कृष्णः? तत्र सूर्यस्य अस्तमेव कृतवान्। तत्पश्चात् तस्य हननात् अनन्तरमेव सूर्यस्य दर्शनं भवति। एवं बहवः प्रसङ्गाः सन्ति। कर्णस्य विषये पश्यतु, कर्णः तस्य रथस्य उन्मूलनार्थम् अर्जुनं प्रति तत्र आज्ञां स्वीकुर्वन् आसीत्, तदानीं तस्य हननं भवति। सः युद्धार्थे सन्नद्धः नासीत्, तदा तस्य हननं भवति। एवमेव बहवः प्रसङ्गाः सन्ति यत्र तत्र पाण्डवेषु तत्र असत्यमार्गेण तत्र विजयं दृश्यते, विजयं प्राप्यते। तदा को धर्मः, किं सत्यम् इति प्रश्नः उद्भवति। इदानीं किञ्चित् चिन्तनं कुर्मः। यतः अस्माकं मनसि अपि पाण्डवाः धर्मस्थाः, धर्मज्ञाः,
अपि च कौरवाः अधर्मज्ञाः इति भासते अस्माकं मनसि, परन्तु इदमित्थम् इति वक्तव्यं किल? एतस्य चिन्तनं किञ्चित् कुर्मः। प्रथमतः युधिष्ठिरस्य विषये। पाण्डवानां पक्षे किमासीत्? पाण्डवानां पक्षे अन्योन्यमासीत्। व्यष्टिविषये, व्यक्तिविषये, स्वयं विषये, स्वार्थविषये यद्यपि तत्र विरोधः भवति, विजयः न भवति, तथापि ते सर्वे त्यागं कृतवन्तः। युधिष्ठिरः सत्यवान्, तस्य मनसि असत्यं वक्तुम् इच्छा नासीत्, परन्तु त्यागं कृतवान्। किमर्थं? पक्षस्य दृष्ट्या, समष्टिदृष्ट्या। यद्यहम् इदानीम् अश्वत्थामो हतः इति न वदामि चेत् तदानीं द्रोणस्य निर्मूलनं कर्तुं न शक्यते। द्रोणस्य निर्मूलनेन पक्षस्य अभ्युदयमस्ति। अतः स्वार्थस्य त्यागं कृत्वा असत्यम् उक्तवान्। जयद्रथस्य विषये अर्जुनस्य तत्र रक्षणम् अपेक्षितमासीत्। अत एव कृष्णः किञ्चित् तन्त्रं कृत्वा तस्य निर्मूलनं कृतवान्। कर्णस्य विषयेपि तथा। सः अतिशूरः आसीत्। तथापि तत्र सूर्यस्य अनुग्रहेण विशेषशक्तिं प्राप्तवान् सः। अतः तस्य वधं कर्तुं केनापि असाध्यमासीत्। अतः किञ्चित् तत् अतिरिक्तमार्गम् अपेक्षितमासीत्। तदानीमपि समष्टिदृष्ट्या पाण्डवानां विजयः, धर्मस्य विजयः, धर्मस्य रक्षणम् इत्येव चिन्तनं कृत्वा तैः तत्र असत्यमार्गम् अथवा अधर्ममार्गं प्राप्तमिति दृश्यते किल? परन्तु कौरवैः तथा न कृतम्। किञ्चित् काचित् चर्चां कुर्मः इदानीं। भीष्मपितामहः इति प्रसिद्धः। दुर्योधनः भीष्मं सेनापतिरूपेण अधिष्ठितवान्। सेनापतिरूपेण भीष्मः किं कार्यम् अकरोत्, किं कार्यं कृतवान् सः? द्रौपदी तत्र आगत्य पाण्डवानां विजयमधिकृत्य, भो पितामह, पाण्डवाः तत्र धर्मस्य कृते युद्धे नियुक्तवन्तः। इदानीं तेषां विजयस्तु भवतां हस्ते अस्ति। भवतः वधं केनापि कर्तुं न शक्यते। तत्र किमपि उपायं सूचयतु इति। तदानीं भीष्मः किं कृतवान्? तत्र यदि शिखण्डी मम अग्रे आगच्छति तदा अहं युद्धं न करोमि इति उक्तवान्। एतत् कथं? सः तस्य प्रतिज्ञानिर्वहणमेव तत्र मार्गम् इति चिन्तितवान्। किन्तु अहं सेनापतिः, तत्र एतं रहस्यं तत्र केनापि मया तत्र न वक्तव्यम् इति चिन्तनं न कृतवान्। किन्तु तस्य
प्रतिज्ञानिर्वहणेन एतद् भवति इति रहस्यम् उक्तवान्। एतत् कथम्? एतद् धर्मं वा? एषः धर्मः वा? वदतु। यदि सः इदानीम् अहं सेनापतिः अस्मि, सेनापतिरूपेण युद्धं करोमि इति तत्र वाक्यं दत्तवान् किल दुर्योधनं प्रति, परन्तु निर्वहणं न कृतवान्। यदा शिखण्डिः आगतवान् तदा तत्र युद्धस्य समाप्तिः कृतवान्। एषः धर्मः वा? चिन्तयतु भवान् एव। कर्णस्य विषये किम् अभवत्? कर्णस्य पिता सूर्यः तस्य विशेषवस्त्राणि कर्णकुण्डलानि दत्त्वा तस्य विशिष्टशक्तिमपि उक्त्वा एषा शक्तिः तत्र कदापि तेभ्यः अपि न दातव्यम् इति उक्तवान्। परन्तु सः ज्ञातवान् इदानीम् इन्द्रः तत्र तस्य रूपमार्जनं कृत्वा आगतवान्। केवलं मम विषये विजयं मा भवतु इति तस्य चिन्तनमस्ति, अतः अहं न ददामि इति न चिन्तितवान्। परन्तु सः तत्र सर्वत्र तस्य कीर्तिः कथम् आसीत्? कर्णस्तु दानशूरकर्णः इति। यदि न दास्यामि तदा किं भवति? अहं दानशूरकर्णः न भवामि इति तत्र स्वार्थमेव चिन्तितवान्। तस्य सेनां प्रति, दुर्योधनं प्रति, विजयं प्रति चिन्तितवान् वा? नैव। व्यक्तिः यदि व्यक्तिहितं चिन्त्यते अनर्थाः एव भवन्ति। भीष्मस्य विषये दुर्योधनस्य अपजयस्य कारणं। पुनः कर्णः यदि तत्र समष्टिविषये चिन्तितवान् स्यात् तदा तत्र विजयः कौरवाणामेव भवेत्। पुनः अग्रे कर्णः तत्र एवं सर्वे स्वार्थमेव चिन्तितवन्तः। यदा स्वार्थं चिन्त्यते किं भवति इति तत्र प्रत्यक्षम् अग्रे एव दृश्यते अस्माभिः। अतः पाण्डवाः ये समष्टिविजयार्थं, समष्टियोगक्षेमार्थम् असत्यम् अधर्मं कृतवन्तः इति दृश्यते, तत्सर्वं सत्यमेव भवति, तत्सर्वं धर्ममेव भवति। इदानीं धर्मः खलु यत्किञ्चित् कृतं युधिष्ठिरेण, यत्किञ्चित् कृष्णेन कृतं, सर्वैः यत् कृतं द्रौपद्या कृतं, तत्सर्वमपि धर्मः भवति, सत्यं भवति इदानीं। परन्तु तत्र व्यक्ति उद्देशेन कौरवपक्षे यत् कृतं तैः तत्सर्वम् अधर्मः एव, स्वार्थमेव आसीत्। अतः एव यतो धर्मः ततो जयः। यत्र पाण्डवानां विषये तत्र सर्वेषां हिताय, सर्वेषां सुखाय इति यदुच्यते तदाचरितम्। अत एव इदानीमपि तत् धर्मः एव, सत्यमेव। यतो धर्मः ततो जयः इति पाण्डवानां विजयः अभवत्।